ज्ञेयम् समग्रम् माम् यथा ज्ञास्यसि तच्छृणु। ज्ञानम् तेऽहम् सविज्ञानम् इदम् वक्ष्यामि अशेषतः। यज्ञात्वा नेह भूयोऽन्यज्ञातव्यम् अवशिष्यते। मनुष्याणाम् सहस्रेषु कश्चिद्यतति सिद्धये। यततामपि सिद्धानाम् कश्चिन्माम् वेत्ति तत्त्वतः। भूमिरापो नलो वायुः मनो बुद्धिरेव च। अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टधा। अपरेयम् इतस्त्वन्याम् प्रकृतिम् विद्धि मे पराम्। जीवभूताम् महाबाहो ययेदम् धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणीति उपधारय। अहम् कृष्णस्य जगतः प्रभवः प्रलयस्तथा। मत्तः परतरम् नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदम् प्रोतम् सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु शब्दः के पौरुषम् ऋषु। पुण्यो गन्धः पृथिव्याम् च तेजश्चास्मि विभावसौ। जीवनम् सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजाम् माम् सर्वभूतानाम् विद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बलम् बलवताम् चाहम् कामरागविवर्जितम्। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये। मत्त एवेति तान् विद्धि न त्वम् तेषु ते मयि। त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदम् जगत्। मोहितम् नाभिजानाति मामेभ्यः परमव्ययम्। दैवी एषा गुणमयी मम माया दुरत्यया। मामेव ये प्रपद्यन्ते मायाम् एताम् तरन्ति ते। न माम् दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः। मायया बहृतज्ञाना आसुरम् भावमाश्रिताः। चतुर्विधा भजन्ते माम् जनाः सुकृतिनोऽर्जुन। आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषाम् ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थम् अहम् स च मम प्रियः। उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम्। आस्थितः स हि युक्तात्मा मामेवानुत्तमाम् गतिम्। बहूनाम् जन्मनामन्ते ज्ञानवान् माम् प्रपद्यते। वासुदेवः सर्वमिति समात्मा सुदुर्लभः। कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः। तम् तम् नियममास्थाय प्रकृत्या नियता स्वया। यो यो याम् याम् तनुम् भक्तः श्रद्धयार्चितुमिच्छति। तस्याचलाम् श्रद्धाम् तामेव विदधाम्यहम्। ससाया श्रद्धया युक्तस्तस्याराधनमीयते। लभते च तत्कामान् मयैव विहितान्। अन्तवत्तु परम् तेषाम् तद्भवत्यल्पमेधसाम्। देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तम् व्यक्तिमापन्नम् मन्यन्ते मामबुद्धयः। परम् भावम् अजानन्तो ममाव्ययम् अनुत्तमम्। नाहम् प्रकाश सर्वस्य योगमाया समावृतः। मूढोऽयम् नाभिजानाति लोको मामजमव्ययम्। वेदाहम् समतीतानि वर्तमानानि चार्जुन। भविष्याणि च भूतानि माम् तु वेद न कश्चन। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत। सर्वभूतानि सम्मोहम् सर्गे यान्ति परन्तप। येषाम् तन्तगतम् पापम् जनानाम् पुण्यकर्मणाम्। ते द्वन्द्वमोहनिर्मुक्ता भजन्ते माम् दृढव्रताः। जरामरणमोक्षाय मामाश्रित्य यतन्ति ये। ते ब्रह्म तद्विदुः आध्यात्मम् कर्म चाखिलम्। साधिभूतादिदैवम् माम् साधियज्ञम् च ये विदुः। प्रयाणकालेऽपि च माम् ते विदुर्युक्तचेतसः। ॐ तत्सदिति श्रीमद्